ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टो यमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 30 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे भाषार्थकेषु धातुषु तत्र कुशि घट घटि ब्रूहि बर्ह वल्ह गुप धूप विच्छ चीव इत्येते भाषार्थकाः धातवः अस्माभिः पठिताः। सर्वेषु लकारेषु एतेषां रूपाणि उक्तानि। तत्र मूले अपि यथा कानिचन लटः रूपाणि दत्तानि, पाटयति पोटयति लोटयति तुञ्जयति तुञ्जति घाटयति घण्टयति इत्यादि। गतपाठे व्याख्याभागः न स्पृष्टः अभूत्। एवञ्च अयं 30 पाठः सम्पन्नः। अधुना तावत् चुरादिप्रकरणस्यास्य अस्मत्क्रमे एषः 31 पाठः आरब्धो भवति। अग्रिमः धातुः च भवति पूथ इति। पूथ इति धातोः रूपाणि वक्तव्यानि सन्ति। णिचि लघुपदगुणे च सति पोथि इति धातुः अत्र सिद्धः भवति। अस्य लटिपरस्मैपदपक्षे पोथयति पोथयतः पोथयन्ति पोथयसि पोथयथः पोथयथ पोथयामि पोथयावः पोथयामः। आत्मनेपदपक्षे पोथयते पोथयेते पोथयन्ते पोथयसे पोथयेथे पोथयध्वे पोथये पोथयावहे पोथयामहे। लिटिपरस्मैपदपक्षे पोथयाञ्चकार पोथयाञ्चक्रतुः पोथयाञ्चक्रुः पोथयाञ्चकर्थ पोथयाञ्चकृतुः पोथयाञ्चक्र पोथयाञ्चकार पोथयाञ्चकर पोथयाञ्चकृव पोथयाञ्चकृम। ततः भुवि लिटि पोथयां बभूव पोथयां बभूवतुः पोथयां बभूवुः पोथयां बभूविथ पोथयां बभूवथुः पोथयां बभूव पोथयां बभूव पोथयां बभूविव पोथयां बभूविम। लिटि असिलिटि पोथयामास पोथयामासतुः पोथयामासुः पोथयामासिथ पोथयामासथुः पोथयामास पोथयामास पोथयामासिव पोथयामासिम। आत्मनेपदपक्षे पोथयाञ्चक्रे पोथयाञ्चक्राते पोथयाञ्चक्रिरे पोथयाञ्चकृषे पोथयाञ्चक्राथे पोथयाञ्चकृढ्वे पोथयाञ्चक्रे पोथयाञ्चकृवहे पोथयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे पोथयिता पोथयितारौ पोथयितारः पोथयितासे पोथयितासि पोथयितास्थः पोथयितास्थ पोथयितास्मि पोथयितास्वः पोथयितास्मः। आत्मनेपदपक्षे पोथयिता पोथयितारौ पोथयितारः पोथयितासे पोथयितासाथे पोथयिताध्वे पोथयिताहे पोथयितास्वहे पोथयितास्महे। लुटिपरस्मैपदपक्षे पोथयिष्यति पोथयिष्यतः पोथयिष्यन्ति पोथयिष्यसि पोथयिष्यत्थः पोथयिष्यथ पोथयिष्यामि पोथयिष्यावः पोथयिष्यामः। आत्मनेपदपक्षे पोथयिष्यते पोथयिष्येते पोथयिष्यन्ते
पोथयिष्यसे पोथयिष्येथे पोथयिष्यध्वे पोथयिष्ये पोथयिष्यावहे पोथयिष्यामहे। लुटि परस्मैपदपक्षे पोथयतु पोथयतात् पोथयतां पोथयन्तु पोथय पोथयतात् पोथयतं पोथयत पोथयानि पोथयाव पोथयाम। आत्मनेपदपक्षे पोथयतां पोथयेतां पोथयन्तां पोथयस्व पोथयेथां पोथयध्वं पोथयै पोथयावहै पोथयामहै। लङि परस्मैपदपक्षे अपोथयत् अपोथयताम् अपोथयन् अपोथयः अपोथयतम् अपोथयत अपोथयम् अपोथयाव अपोथयाम। आत्मनेपदपक्षे अपोथयत अपोथयेताम् अपोथयन्त अपोथयथाः अपोथयेथाम् अपोथयध्वम् अपोथये अपोथयावहि अपोथयामहि। विधिलिङ्गि परस्मैपदपक्षे पोथयेत् पोथयेतां पोथयेयुः पोथयेः पोथयेतं पोथयेत पोथयेयं पोथयेव पोथयेम। आत्मनेपदपक्षे पोथयेत पोथयेयातां पोथयेरन् पोथयेथाः पोथयेयाथां पोथयेध्वं पोथयेय पोथयेवहि पोथयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे पोथ्यात् पोथ्यास्तां पोथ्यासुः पोथ्याः पोथ्यास्तं पोथ्यास्त पोथ्यासं पोथ्यास्व पोथ्यास्म। आत्मनेपदपक्षे पोथयीषीष्ट पोथयीषीयास्तां पोथयीषीरन् पोथयीषीष्ठाः पोथयीषीयास्तां पोथयीषीध्वं पोथयीषीय पोथयीषीवहि पोथयीषीमहि। लुङि परस्मैपदपक्षे अपूपुथत् अपूपुथताम् अपूपुथन् अपूपुथः अपूपुथतम् अपूपुथत अपूपुथम् अपूपुथाव अपूपुथाम। आत्मनेपदपक्षे अपूपुथत अपूपुथेताम् अपूपुथन्त अपूपुथथाः अपूपुथेथाम् अपूपुथध्वम् अपूपुथे अपूपुथावहि अपूपुथामहि। लृङि परस्मैपदपक्षे अपोथयिष्यत् अपोथयिष्यताम् अपोथयिष्यन् अपोथयिष्यः अपोथयिष्यतम् अपोथयिष्यत अपोथयिष्यम् अपोथयिष्याव अपोथयिष्याम। आत्मनेपदपक्षे अपोथयिष्यत अपोथयिष्येताम् अपोथयिष्यन्त अपोथयिष्यथाः अपोथयिष्येथाम् अपोथयिष्यध्वम् अपोथयिष्ये अपोथयिष्यावहि अपोथयिष्यामहि इति पुथधातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते लोकृ इति। तत्र णिचि सति लोकि इति धातुः भवति। अयं धातुः रुदितो वर्तते। लुङि अत्र विशेषः वक्ष्यते लोकृ लोचृ इत्यत्रापि। आदौ वयं लोकृ इति धातोः रूपाणि आशीर्लिङ्गलकारं यावत् वदामः ततः लुङि अत्र यः विशेषः उच्यमानः अस्ति तं विशेषं द्रक्ष्यामः। लटि परस्मैपदपक्षे लोकयति लोकयतः लोकयन्ति लोकयसि लोकयथः लोकयथ लोकयामि लोकयावः लोकयामः। आत्मनेपदपक्षे लोकयते लोकयेते लोकयन्ते लोकयसे लोकयेथे लोकयध्वे लोकये लोकयावहे लोकयामहे। लिटि परस्मैपदपक्षे लोकयाञ्चकार लोकयाञ्चक्रतुः लोकयाञ्चक्रुः लोकयाञ्चकर्थ लोकयाञ्चक्रतुः लोकयाञ्चक्र लोकयाञ्चकार लोकयाञ्चकर लोकयाञ्चकृव लोकयाञ्चकृम। आत्मनेपदपक्षे नैव भुवि लिटि लोकयां बभूव लोकयां बभूवतुः लोकयां बभूवुः लोकयां बभूविथ लोकयां बभूवथुः लोकयां बभूव लोकयां बभूव लोकयां बभूविव लोकयां बभूविम। असिलिटि लोकयामास लोकयामासतुः लोकयामासुः लोकयामासिथ लोकयामासथुः लोकयामास लोकयामास लोकयामासिव लोकयामासिम। आत्मनेपदपक्षे लोकयाञ्चक्रे लोकयाञ्चक्राते लोकयाञ्चक्रिरे
लोकयाञ्चकृषे लोकयाञ्चक्राथे लोकयाञ्चकृड्ढे लोकयाञ्चक्रे लोकयाञ्चकृवहे लोकयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे लोकयिता लोकयितारौ लोकयितारः लोकयितासि लोकयितास्थः लोकयितास्था लोकयितास्मि लोकयितास्वः लोकयितास्मः। आत्मनेपदपक्षे लोकयिता लोकयितारौ लोकयितारः लोकयितासे लोकयितासाथे लोकयिताध्वे लोकयिताहे लोकयितास्वहे लोकयितास्महे। लृटि परस्मैपदपक्षे लोकयिष्यति लोकयिष्यतः लोकयिष्यन्ति लोकयिष्यसि लोकयिष्यथः लोकयिष्यथ लोकयिष्यामि लोकयिष्यावः लोकयिष्यामः। आत्मनेपदपक्षे लोकयिष्यते लोकयिष्येते लोकयिष्यन्ते लोकयिष्यसे लोकयिष्येथे लोकयिष्यध्वे लोकयिष्ये लोकयिष्यावहे लोकयिष्यामहे। लोटि परस्मैपदपक्षे लोकयतु लोकयतात लोकयतां लोकयन्तु लोकय लोकयतात लोकयतं लोकयत लोकयानि लोकयाव लोकयाम। आत्मनेपदपक्षे लोकयतां लोकयेतां लोकयन्तां लोकयस्व लोकयेथां लोकयध्वं लोकयै लोकयावहै लोकयामहै। लङि परस्मैपदपक्षे अलोकयत् अलोकयताम् अलोकयन् अलोकयः अलोकयतम् अलोकयता अलोकयम् अलोकयाव अलोकयाम। आत्मनेपदपक्षे अलोकयता अलोकयेताम् अलोकयन्त अलोकयथाः अलोकयेथाम् अलोकयध्वम् अलोकये अलोकयावहि अलोकयामहि। विधिलिङि परस्मैपदपक्षे लोकयेत लोकयेतां लोकयेयुः लोकयेः लोकयेतं लोकयेत लोकयेयं लोकयेव लोकयेम। आत्मनेपदपक्षे लोकयेत लोकयेयातां लोकयेरन् लोकयेथाः लोकयेयाथां लोकयेध्वं लोकयेय लोकयेवहि लोकयेमहि। आश्रीलिङि परस्मैपदपक्षे लोक्यात् लोक्यास्तां लोक्यासुः लोक्याः लोक्यास्तं लोक्यास्ता लोक्यासं लोक्यास्व लोक्यास्म। आत्मनेपदपक्षे लोकयिषीष्ट लोकयिषीयास्तां लोकयिषीरन् लोकयिषीष्ठाः लोकयिषीयास्थां लोकयिषीढ्वं लोकयिषीय लोकयिषीवहि लोकयिषीमहि इति इमानि अत्र रूपाणि भवन्ति। अधुना तावत् अग्रे लुङ्लकारः अस्ति, तत्र कश्चन विशेषः उच्यमानः वर्तते। व्याख्याता तत्र कथयन्नस्ति अलुलोकत् अलुलोचत् इत्यत्र उपधाह्रस्वे प्राप्ते केन णौचङ्ग्युपधाया ह्रस्वः इत्यनेन इति भावः। यदि उपधाह्रस्वः स्यात् तर्हि तु अलुलुकत् इति किमपि रूपं स्यात्, परन्तु रूपम् अत्र अपेक्षितमस्ति अलुलोकत् इति। लोचृ इत्यस्य च अलुलोचत् इति सम्यक्। अतः तदर्थं विशिष्टा काचित् व्यवस्था उच्यमाना वर्तते। अपि च व्याख्यात्रा तत्र तत्र पूर्वं पठितेषु पठितानां ऋदितान् धातूनां समये ऋदित्करणस्य प्रयोजनं यदुक्तं नाग्लोपिशा सृजिताम् इति, तत् प्रयोजनम् इदानीम् अस्माभिः पठ्यमानं वर्तते। अतः तत् पठामः। अग्रे सूत्रं मूले दृश्यते। यद्यपि लोकृलोचृ एतदनन्तरम् अन्येपि धातवः सन्ति भाषार्थकाः, परन्तु एतत् सम्बद्धं सूत्रम् इदानीं पठनीयमेव भवति, यतोहि लकारक्रमे वयं भवामः। तदनन्तरमेव णदकुप इत्यादीनां भाषार्थकानां धातूनां रूपाणि वदिष्यामः। लोचृधातोः अपि रूपाणि पश्चादेव वदिष्यामः, यतोहि लोचृधातोः विशेषः अपि एतेन सूत्रेण उच्यमानः वर्तते। सद्यः वयं लोकृधातोः रूपाणि वदन्तः स्मः। सूत्रमस्ति नाग्लोपिशा स्मृतिताम् इति। अत्र पदच्छेदः आदौ द्रष्टव्यः। सूत्रे न इति अव्ययं भवति पदम्। अग्लोपिशा स्मृतिताम् इति षष्ठ्यन्तं, षष्ठीविभक्तेः बहुवचनान्तं भवति। समीचीनं।
द्वितीयस्य पदस्य नाम अग्लोपि शास्त्रुजनाम् इत्येतस्य पदस्य प्रकृते विग्रहः द्रष्टव्यः। तत्र अकः लोपः अग्लोपः, अग्लोपः अस्य अस्ति इति अग्लोपी, समीचीनम् इति एकं नाम अवान्तरपदम्, एकं नाम समस्तपदं खलु, समस्तपदे अपि अन्तः यत् प्रथमं पदमस्ति तस्य विग्रहः उक्तः। इदानीं ऋदित् इति शब्दः अपि दृश्यते समस्तपदे, तस्य विग्रहः कथं, ऋत् इत यस्य सः ऋदित्। इदानीम् इतरेतरयोगद्वन्द्वम् अत्र नाम विग्रहम् अत्र कुर्मः। अग्लोपी च शासिश्च, द्वितीयः विषयः कः अस्ति, शासिः नाम शासु अनुशिष्टौ इत्यादि धातुः इति धातुः। ऋदित् च अग्लोपि शास्रुदितः, एवं रीत्या इतरेतरयोगद्वन्द्वः भवति। तेषाम् अग्लोपि शास्रुदिताम् इत्येवं। तत्र व्याख्याता कथयति णौचङ्ग्युपधायाः ह्रस्वः इत्यनुवर्तते, णौ इत्यावर्तते, नाम णौ इत्येतस्य आवर्तनं क्रियते, नाम द्विः तदत्र उच्यते। एकं नाम तर्हि एकं णौ इति पदम् अग्लोपिनः इत्यत्र अन्वेति इति कथयति व्याख्याता। एकम् अग्लोपिन इत्यत्र अन्वेति, द्वितीयं तु निषेधे परनिमित्तं, तदाह णिच्यग्लोपिन इत्यादि सूत्रार्थः द्रष्टव्यः। किमुक्तं मूले, णिचि नाम णिचि परतः अग्लोपिनः शास्तेः, अग्लोपि यः धातुः अस्ति सः, शास् धातुः यः अस्ति सः, रुदितान् रुदित् यः धातुः अस्ति, यः अस्माकं पुरतः उपस्थितः एव अस्ति, लोकृलोचृ इति च उपधायाः ह्रस्वो न स्यात् चङ्परेण, णौचङ्ग्युपधायाः ह्रस्वः इत्यनेन प्राप्तस्य ह्रस्वस्य अयं निषेधः। समीचीनम्। अतः तत्र अलुलोकत् इत्यत्र लकारात् परतः यः ओकारः अस्ति उपधाभूतः, तस्य ह्रस्वः न भवति। व्याख्याता कथयति अलुलोकदिति ऋदित्वान्नाग्लोपीति निषेधेन उपधाह्रस्वाभावे सति लघुपरकत्वाभावान्नाभ्यासदीर्घः इति भावः, अभ्यासदीर्घो यत्र न भवति। एवं खलु इति कश्चन विशेषः अत्रोक्तः। इदानीं तर्हि रूपाणि वक्तव्यानि। तत्र लटि लुङि परस्मैपदपक्षे अलुलोकत् अलुलोकताम् अलुलोकन्, अलुलोकः अलुलोकतम् अलुलोकत अलुलोकम् अलुलोकाव अलुलोकाम, आत्मनेपदपक्षे अलुलोकत अलुलोकेताम् अलुलोकन्त अलुलोकथाः अलुलोकेताम् अलुलोकध्वम् अलुलोके अलुलोकावहि अलुलोकामहि, आशीर्लिङि परस्मैपदपक्षे आम् अलोकयिष्यत् अलोकयिष्यताम् अलोकयिष्यन्, अलोकयिष्यः अलोकयिष्यतम् अलोकयिष्यत अलोकयिष्यम् अलोकयिष्याव अलोकयिष्याम, आत्मनेपदपक्षे अलोकयिष्यत अलोकयिष्येताम् अलोकयिष्यन्त अलोकयिष्यथाः अलोकयिष्येथाम् अलोकयिष्यध्वम् अलोकयिष्ये अलोकयिष्यावहि अलोकयिष्यामहि। समीचीनम्। इदानीं लोचृ इति धातोः रूपाणि वयं कथयामः। लोकृति वदेव भवति, णिचि लोचि इति धातुः भवति, तस्य लटिपरस्मैपदपक्षे लोचयति लोचयतः लोचयन्ति लोचयसि लोचयथः लोचयथः लोचयामि लोचयावः लोचयामः, आत्मनेपदपक्षे लोचयते लोचयेते लोचयन्ते लोचयसे लोचयेथे लोचयध्वे लोचये लोचयावहे लोचयामहे, लिटिपरस्मैपदपक्षे लोचयान् चकार लोचयान् चक्रतुः लोचयान् चक्रुः लोचयान् चकर्थ लोचयान् चक्रथुः लोचयान् चक्रलोचयान् चकार लोचयान् चक्रलोचयान् चकृव लोचयान् चकृम। भुविलिटि लोचयां बभूव लोचयां बभूवतुः लोचयां बभूवुः लोचयां बभूविध लोचयां बभूवतुः लोचयां बभूव लोचयां बभूव लोचयां बभूविव लोचयां बभूविम।
असिलिटी लोचयामास लोचयामासतुः लोचयामासुः लोचयामासिथ लोचयामासथुः लोचयामासा लोचयामास लोचयामासिव लोचयामासिम। ततः अग्रे लुटि परस्मैपदपक्षे नैव लिटि आत्मनेपदपक्षे लोचयाञ्चक्रे लोचयाञ्चक्राते लोचयाञ्चक्रिरे लोचयाञ्चकृषे लोचयाञ्चक्राथे लोचयाञ्चकृढ्ढे लोचयाञ्चक्रे लोचयाञ्चकृवहे लोचयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे लोचयिता लोचयितारो लोचयितारः लोचयितासि लोचयितास्तः लोचयितास्था लोचयितास्मि लोचयितास्वः लोचयितास्मः। आत्मनेपदपक्षे लोचयिष्यते लोचयिष्येते लोचयिष्यन्ते लोचयिष्यसे लोचयिष्येथे लोचयिष्यद्ध्ये लोचयिष्ये लोचयिष्यावहे लोचयिष्यामहे। तथा लोटि परस्मैपदपक्षे लोचयतु लोचयतात् लोचयतां लोचयन्तु लोचय लोचयतात् लोचयतं लोचयता लोचयानि लोचयाव लोचयाम। आत्मनेपदपक्षे लोचयतां लोचयेतां लोचयन्तां लोचयस्व लोचयेथां लोचयध्वं लोचयै लोचयावहै लोचयामहि। लङि परस्मैपदपक्षे अलोचयत् अलोचयताम् अलोचयन् अलोचयः अलोचयतम् अलोचयत अलोचयम् अलोचयाव अलोचयाम। आत्मनेपदपक्षे तत्र अलोचयत अलोचयेताम् अलोचयन्त अलोचयथाः अलोचयेथाम् अलोचयध्वम् अलोचये अलोचयावहि अलोचयामहि। विधिलिङि परस्मैपदपक्षे लोचयेत् लोचयेतां लोचयेयुः लोचयेः लोचयेतं लोचयेत लोचयेयं लोचयेव लोचयेम। आत्मनेपदपक्षे लोचयेत लोचयेयातां लोचयेरन् लोचयेथाः लोचयेयाथां लोचयेध्वं लोचयेय लोचयेवहि लोचयेमहि। आशीलिङि परस्मैपदपक्षे लोच्यात् लोच्यास्तां लोच्यासुः लोच्याः लोच्यास्तं लोच्यास्ता लोच्यासं लोच्यास्व लोच्यास्म। आत्मनेपदपक्षे लोचयिषीष्ट लोचयिषीयास्तां लोचयिषीरन् लोचयिषीष्ठाः लोचयिषीयास्थां लोचयिषीध्वं लोचयिषीय लोचयिषीवहि लोचयिषीमहि। ततः अग्रे तत्र लुङ्लकारः भवति नाग्लोपिशासुरुद्नाम् इति अत्रापि स्मर्तव्यम्। अलुलुचत् इति न भवति, अलुलोचत् इत्यादीनि एव रूपाणि भवन्ति। अतः अलुलोचत् अलुलोचताम् अलुलोचन् अलुलोचः अलुलोचतम् अलुलोचत अलुलोचम् अलुलोचाव अलुलोचाम। आत्मनेपदपक्षे अलुलोचत अलुलोचेताम् अलुलोचन्त अलुलोचथाः अलुलोचेथाम् अलुलोचध्वम् अलुलोचे अलुलोचावहि अलुलोचामहि इति एते ये विशिष्टाः नियमाः सन्ति। भुवादिगणे कमेरणिङ् इत्यत्र च यत् प्रकरणं पठितं णेः विषये प्रकृते च चुरादिप्रकरणे ये नियमाः पठ्यमानाः वर्तन्ते ते सर्वेपि अवधानेन बुद्धौ स्थापनीयाः। यतोहि अग्रिमप्रकरणं णिच् प्रकरणं नाम हेतुमण्णिच् प्रकरणं वर्तते, तत्र बहवः विशेषाः अस्माभिः द्रष्टव्याः वर्तन्ते। अस्तु, लृङि परस्मैपदपक्षे अलोचयिष्यत् अलोचयिष्यताम् अलोचयिष्यन् अलोचयिष्यः अलोचयिष्यतम् अलोचयिष्यत अलोचयिष्यम् अलोचयिष्याव अलोचयिष्याम। नाम अग्रिमे हेतुमण्णिच् प्रकरणे एतेषां सिद्धान्तानां पदे पदे अपेक्षा भविष्यति। नाग्लोपिशासुरुद्नामेति कमेरणिङ् इत्यत्र च या व्यवस्था पठिता इति च। अस्तु, लृङि आत्मनेपदपक्षे अलोचयिष्यत् अलोचयिष्यताम् अलोचयिष्यन् अलोचयिष्यः अलोचयिष्यतम् अलोचयिष्यत अलोचयिष्यम् अलोचयिष्याव अलोचयिष्याम इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे धातुः दृश्यते णद इति। भाषार्थकेषु णद इति अस्ति, णोपदेशः वर्तते। णोनः इत्यनेन नकारस्य णकारः भवति। णिचि उपधावृद्धौ नादि इति धातुः भवति। तस्य लटि परस्मैपदपक्षे नादयति नादयतः नादयन्ति नादयसि नादयथः नादयथ नादयामि नादयावः नादयामः। आत्मनेपदपक्षे
नादयते नादयेते नादयन्ते नादयसे नादयेथे नादयध्वे नादये नादयावहे नादयामहे। लीटि परस्मैपदपक्षे नादयान् चकार नादयान् चक्रतुः नादयान् चक्रुः नादयान् चकर्थ नादयान् चक्रतुः नादयान् चक्र नादयान् चकार नादयान् चक्र नादयान् चक्रुव नादयान् चक्रुम। ततः आत्मनेपदपक्षे तत्र नैव भुवि लिटि नादयां बभूव नादयां बभूवतुः नादयां बभूवुः नादयां बभूविथ नादयां बभूवथुः नादयां बभूव नादयां बभूव नादयां बभूविव नादयां बभूविम। ततः असि लिटि नादयामास नादयामासतुः नादयामासुः नादयामासिथ नादयामासथुः नादयामास नादयामास नादयामासिव नादयामासिम। आत्मनेपदपक्षे नादयान् चक्रे नादयान् चक्राते नादयान् चक्रिरे नादयान् चकृषे नादयान् चक्राथे नादयान् चकृढ्वे नादयान् चक्रे नादयान् चक्रुवहे नादयान् चक्रुमहे। लुटि परस्मैपदपक्षे नादयिता नादयितारौ नादयितारः नादयितासि नादयितासा नादयितास्तः नादयितास्थ नादयितास्मि नादयितास्वः नादयितास्मः। आत्मनेपदपक्षे नादयिता नादयितारौ नादयितारः नादयितासे नादयितासाथे नादयिताध्वे नादयिताहे नादयितास्वहे नादयितास्महे। लृटि परस्मैपदपक्षे नादयिष्यति नादयिष्यतः नादयिष्यन्ति नादयिष्यसि नादयिष्यथः नादयिष्यथ नादयिष्यामि नादयिष्यावः नादयिष्यामः। आत्मनेपदपक्षे नादयिष्यते नादयिष्येते नादयिष्यन्ते नादयिष्यसे नादयिष्येथे नादयिष्यध्वे नादयिष्ये नादयिष्यावहे नादयिष्यामहे। ततः लोटि परस्मैपदपक्षे नादयतु नादयतात् नादयतां नादयन्तु नादय नादयतात् नादयतं नादयत नादयानि नादयाव नादयाम। आत्मनेपदपक्षे नादयतां नादयेतां नादयन्तां नादयस्व नादयेथां नादयध्वं नादयै नादयावहै नादयामहै। लङि परस्मैपदपक्षे अनादयत् अनादयताम् अनादयन् अनादयः अनादयतम् अनादयत अनादयम् अनादयाव अनादयाम। आत्मनेपदपक्षे अनादयत अनादयेताम् अनादयन्त अनादयथाः अनादयेथाम् अनादयध्वम् अनादये अनादयावहि अनादयामहि। विधिलिङि परस्मैपदपक्षे नादयेत नादयेतां नादयेयुः नादयेः नादयेतं नादयेत नादयेयं नादयेव नादयेम। आत्मनेपदपक्षे नादयेत नादयेयाथां नादयेरन् नादयेथाः नादयेयाथां नादयेध्वं नादयेय नादयेवहि नादयेमहि। आशीर्लिङि परस्मैपदपक्षे नाद्यात् नाद्यास्तां नाद्यासुः नाद्याः नाद्यास्तं नाद्यास्त नाद्यासं नाद्यास्व नाद्यास्म। आत्मनेपदपक्षे नादयीषीष्ट नादयीषीयास्तां नादयीषीरन् नादयीषीष्ठाः नादयीषीयास्तां नादयीषीध्वं नादयीषीय नादयीषीवहि नादयीषीमहि। लुङि परस्मैपदपक्षे अनीनदत् अनीनदताम् अनीनदन् अनीनदः अनीनदतम् अनीनदत अनीनदम् अनीनदाव अनीनदाम। आत्मनेपदपक्षे अनीनदत अनीनदेताम् अनीनदन्त अनीनदथाः अनीनदेथाम् अनीनदध्वम् अनीनदे अनीनदावहि अनीनदामहि। लृङि परस्मैपदपक्षे अनादयिष्यत् अनादयिष्यताम् अनादयिष्यन् अनादयिष्यः अनादयिष्यतम् अनादयिष्यत अनादयिष्यम् अनादयिष्याव अनादयिष्याम। आत्मनेपदपक्षे अनादयिष्यत अनादयिष्येताम् अनादयिष्यन्त अनादयिष्यथाः अनादयिष्येथाम् अनादयिष्यध्वम् अनादयिष्ये अनादयिष्यावहि अनादयिष्यामहि इति अस्य धातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते कुप इति भाषार्थकः। अस्य णिचि लघुपदगुणे च सति कोपि इति धातुः भवति। अत्र लुटि क्षन्तव्यः लटि परस्मैपदपक्षे कोपयति कोपयतः कोपयन्ति कोपयसि कोपयथः कोपयथः कोपयामि कोपयावः कोपयामः। आत्मनेपदपक्षे कोपयते कोपयेते कोपयन्ते कोपयसे कोपयेथे कोपयध्वे कोपये कोपयावहे कोपयामहे। लिटि परस्मैपदपक्षे कोपयाञ्चकार कोपयाञ्चक्रतुः कोपयाञ्चक्रुः कोपयाञ्चकर्थ कोपयाञ्चक्रतुः कोपयाञ्चक्र कोपयाञ्चकार कोपयाञ्चक्र कोपयाञ्चक्रुव कोपयाञ्चक्रुम।
भुविलिटि कोपयां बभूव कोपयां बभूवतुः कोपयां बभूवुः कोपयां बभूविथ कोपयां बभूवथुः कोपयां बभूव कोपयां बभूव कोपयां बभूविव कोपयां बभूविम। असिलिटि कोपयामास कोपयामास तुः कोपयामासुः कोपयामासिथ कोपयामासथुः कोपयामास कोपयामास कोपयामासिव कोपयामासिम। ततः अग्रे कोप आत्मनेपदपक्षे कोपयाञ्चक्रे कोपयाञ्चक्राते कोपयाञ्चक्रिरे कोपयाञ्चकृषे कोपयाञ्चक्राथे कोपयाञ्चकृढ्वे कोपयाञ्चक्रे कोपयाञ्चकृवहे कोपयाञ्चकृमहे। लुटिपरस्मैपदपक्षे कोपयिता कोपयितारो कोपयितारः कोपयितासि कोपयितास्थः कोपयितास्थः कोपयितास्मि कोपयितास्वः कोपयितास्मः। आत्मनेपदपक्षे कोपयिता कोपयितारो कोपयितारः कोपयितासे कोपयितासाथे कोपयिताध्वे कोपयिताहे कोपयितास्वहे कोपयितास्महे। ततः लृटिपरस्मैपदपक्षे कोपयिष्यति कोपयिष्यतः कोपयिष्यन्ति कोपयिष्यसि कोपयिष्यथः कोपयिष्यथ कोपयिष्यामि कोपयिष्यावः कोपयिष्यामः। आत्मनेपदपक्षे कोपयिष्यते कोपयिष्येते कोपयिष्यन्ते कोपयिष्यसे कोपयिष्येथे कोपयिष्यध्वे कोपयिष्ये कोपयिष्यावहे कोपयिष्यामहे। लोटिपरस्मैपदपक्षे कोपयतु कोपयतात् कोपयतां कोपयन्तु कोपय कोपयतात् कोपयतं कोपयता कोपयानि कोपयाव कोपयाम। आत्मनेपदपक्षे कोपयतां कोपयेतां कोपयन्तां कोपयस्व कोपयेथां कोपयध्वं कोपयै कोपयावहै कोपयामहै। लङि परस्मैपदपक्षे अकोपयत् अकोपयताम् अकोपयन् अकोपयः अकोपयतम् अकोपयत अकोपयम् अकोपयाव अकोपयाम। आत्मनेपदपक्षे अकोपयत अकोपयेताम् अकोपयन्त अकोपयथाः अकोपयेथाम् अकोपयध्वम् अकोपये अकोपयावहि अकोपयामहि। विधिलिङि परस्मैपदपक्षे कोपयेत् कोपयेतां कोपयेयुः कोपयेः कोपयेतं कोपयेत कोपयेयं कोपयेव कोपयेम। आत्मनेपदपक्षे कोपयेत कोपयेयातां कोपयेरन् कोपयेथाः कोपयेयाथां कोपयेध्वं कोपयेय कोपयेवहि कोपयेमहि। आशीलिङि परस्मैपदपक्षे कोप्यात् कोप्यास्तां कोप्यासुः कोप्याः कोप्यास्तं कोप्यास्त कोप्यासं कोप्यास्व कोप्यास्म। आत्मनेपदपक्षे कोपयिषीष्ट कोपयिषीयास्तां कोपयिषीरन् कोपयिषीष्ठाः कोपयिषीयास्थां कोपयिषीध्वं कोपयिषीय कोपयिषीवहि कोपयिषीमहि। लुङि परस्मैपदपक्षे अचूकुपत् अचूकुपत् अचूकुपताम् अचूकुपन् अचूकुपः अचूकुपतम् अचूकुपत अचूकुपम् अचूकुपाव अचूकुपाम। आत्मनेपदपक्षे अचूकुपता अचूकुपेताम् अचूकुपन्त अचूकुपथाः अचूकुपेथाम् अचूकुपध्वम् अचूकुपे अचूकुपावहि अचूकुपामहि। लृङि परस्मैपदपक्षे अकोपयिष्यत् अकोपयिष्यताम् अकोपयिष्यन् अकोपयिष्यः अकोपयिष्यतम् अकोपयिष्यत अकोपयिष्यम् अकोपयिष्याव अकोपयिष्याम। आत्मनेपदपक्षे अकोपयिष्यत अकोपयिष्येताम् अकोपयिष्यन्त अकोपयिष्यथाः अकोपयिष्येथाम् अकोपयिष्यध्वम् अकोपयिष्ये अकोपयिष्यावहि अकोपयिष्यामहि। इति कुप धातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते तर्क इति। अस्य रूपाणि कथयामः। तत्र णिचि परतः तर्कि इति धातुः सिद्धः भवति। भाषार्थकेषु अयं भवति, अयम् अपि भवति। तत्र लटि परस्मैपदपक्षे तर्कयति तर्कयतः तर्कयन्ति तर्कयसि तर्कयथः तर्कयथ तर्कयामि तर्कयावः तर्कयामः। आत्मनेपदपक्षे तर्कयते तर्कयेते तर्कयन्ते तर्कयसे तर्कयेथे तर्कयध्वे तर्कये तर्कयावहे तर्कयामहे। लिटि परस्मैपदपक्षे तर्कयाञ्चकार तर्कयाञ्चक्रतुः तर्कयाञ्चक्रुः तर्कयाञ्चकर्थ तर्कयाञ्चक्रतुः तर्कयाञ्चक्र तर्कयाञ्चकार तर्कयाञ्चकर तर्कयाञ्चकृव तर्कयाञ्चकृम। भुविलिटि तर्कयां बभूव तर्कयां बभूवतुः तर्कयां बभूवुः तर्कयां बभूविथ तर्कयां बभूवथुः तर्कयां बभूव तर्कयां बभूव तर्कयां बभूविव तर्कयां बभूविम। असिलिटि
तर्कयामास तर्कयामासतुः तर्कयामासुः तर्कयामासिथ तर्कयामासथुः तर्कयामास तर्कयामास तर्कयामासिव तर्कयामासिम. लुटि. तर्कयिता तर्कयितारौ तर्कयितारः तर्कयितासि. नैव. लिटि आत्मनेपदपक्षे तर्कयाञ्चक्रे तर्कयाञ्चक्राते तर्कयाञ्चक्रिरे तर्कयाञ्चकृषे तर्कयाञ्चक्राथे तर्कयाञ्चकृढ्वे तर्कयाञ्चक्रे तर्कयाञ्चकृवहे तर्कयाञ्चकृमहे. अधुना लुटि परस्मैपदपक्षे तर्कयिता तर्कयितारौ तर्कयितारः तर्कयितासि तर्कयितास्थः तर्कयितास्थ तर्कयितास्मि तर्कयितास्वः तर्कयितास्मः. ततः लुटि आत्मनेपदपक्षे तर्कयिता तर्कयितारौ तर्कयितारः तर्कयितासे तर्कयितासाथे तर्कयिताद्वे तर्कयिताहे तर्कयितास्वहे तर्कयितास्महे. ततः लृटि परस्मैपदपक्षे तर्कयिष्यति तर्कयिष्यतः तर्कयिष्यन्ति तर्कयिष्यसि तर्कयिष्यथः तर्कयिष्यथ तर्कयिष्यामि तर्कयिष्यावः तर्कयिष्यामः. आत्मनेपदपक्षे तर्कयिष्यते तर्कयिष्येते तर्कयिष्यन्ते तर्कयिष्यसे तर्कयिष्येथे तर्कयिष्यद्वे तर्कयिष्ये तर्कयिष्यावहे तर्कयिष्यामहे. लोटि परस्मैपदपक्षे तर्कयतु तर्कयतात् तर्कयतां तर्कयन्तु तर्कय तर्कयतात् तर्कयतं तर्कयत तर्कयाणि तर्कयाव तर्कयाम. आत्मनेपदपक्षे तर्कयतां तर्कयेतां तर्कयन्तां तर्कयस्व तर्कयेथां तर्कयध्वं तर्कयै तर्कयावहै तर्कयामहै. ततः लङि परस्मैपदपक्षे अतर्कयत् अतर्कयताम् अतर्कयन् अतर्कयः अतर्कयतम् अतर्कयत अतर्कयम् अतर्कयाव अतर्कयाम. आत्मनेपदपक्षे अतर्कयता अतर्कयेताम् अतर्कयन्त अतर्कयथाः अतर्कयेथाम् अतर्कयध्वम् अतर्कये अतर्कयावहि अतर्कयामहि. विधिलिङि परस्मैपदपक्षे तर्कयेत् तर्कयेतां तर्कयेयुः तर्कयेः तर्कयेतं तर्कयेत तर्कयेयं तर्कयेव तर्कयेम. आत्मनेपदपक्षे तर्कयेत तर्कयेयातां तर्कयेरन् तर्कयेथाः तर्कयेयाथां तर्कयेध्वं तर्कयेय तर्कयेवहि तर्कयेमहि. आशीलिङि परस्मैपदपक्षे तर्क्यात् तर्क्यास्तां तर्क्यासुः तर्क्याः तर्क्यास्तं तर्क्यास्ता तर्क्यासं तर्क्यास्व तर्क्यास्म. आत्मनेपदपक्षे तर्कयीषीष्ट तर्कयीषीयास्तां तर्कयीषीरन् तर्कयीषीष्ठाः तर्कयीषीयास्थां तर्कयीषीढ्वं तर्कयीषीय तर्कयीषीवहि तर्कयीषीमहि. ततः लुङि परस्मैपदपक्षे अततर्कत् अततर्कताम् अततर्कन् अततर्कः अततर्कतम् अततर्कत अततर्कम् अततर्काव अततर्काम. आत्मनेपदपक्षे अततर्कत अततर्केताम् अततर्कन्त अततर्कथाः अततर्केथाम् अततर्कध्वम् अततर्के अततर्कावहि अततर्कामहि. लृङि परस्मैपदपक्षे अतर्कयिष्यत् अतर्कयिष्यताम् अतर्कयिष्यन् अतर्कयिष्यः अतर्कयिष्यतम् अतर्कयिष्यत अतर्कयिष्यम् अतर्कयिष्याव अतर्कयिष्याम. आत्मनेपदपक्षे अतर्कयिष्यत अतर्कयिष्येताम् अतर्कयिष्यन्त अतर्कयिष्यथाः अतर्कयिष्येथाम् अतर्कयिष्यध्वम् अतर्कयिष्ये अतर्कयिष्यावहि अतर्कयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति. अग्रे धातुः वर्तते वृतु इति भाषार्थकः. एवमेव वृधु इत्यपि अस्ति. तत्र वृतु इत्यत्र मूले कथयति पश्यन्तु. वर्तयति इति एकं लटः रूपं कथयति. वर्धयति इति वृधु इत्येतस्य कथयति. उदित्वात् वर्तति वर्धति इत्यपि कथयति. दिवु इति धातोः पठनसमये उदित्कर्णमपि एणिचः पाक्षिकत्वलिङ्गं भवति इत्युक्तं खलु. तत् स्मारयन् अस्ति. अतः व्याख्याता कथयति उदित्वादिति वृतुवृधुः इत्युदित्वम् उदितो वा इति अण्यन्तात् त्वायामिड्विकल्पार्थम् अण्यन्तात् तु णिचा व्यवधान अणिचा व्यवधानात् नेड् विकल्पप्रसक्तिः अतो णिज्विकल्पो विज्ञायते इति भावः. समानः एव विचारः अस्माभिः दिवु इत्यत्र कृतः. तथैव अस्ति अत्र. तदेव. तर्हि इदानीम् अत्र एतद्धातुद्वयस्य उदितः णिजपक्षे अपि रूपाणि भविष्यन्ति णिजभावपक्षे अपि रूपाणि भविष्यन्ति. अतः तत्र आदौ वृत् इति धातोः रूपाणि वयं वदामः.
उपान्तिमः एषः भाषार्थकेषु अत्र भवति धातुः णिचि परतः लघुपदगुणे च सति वर्ति इति धातुः भवति। तस्य लटिपरस्मैपदपक्षे वर्तयति वर्तयतः वर्तयन्ति वर्तयसि वर्तयत्थः वर्तयथ वर्तयामि वर्तयावः वर्तयामः। आत्मनेपदपक्षे वर्तयते वर्तयेते वर्तयन्ते वर्तयसे वर्तयेथे वर्तयध्वे वर्तये वर्तयावहे वर्तयामहे। लिटिपरस्मैपदपक्षे वर्तयाञ्चकार वर्तयाञ्चक्रतुः वर्तयाञ्चक्रुः वर्तयाञ्चकर्थ वर्तयाञ्चक्रतुः वर्तयाञ्चक्र वर्तयाञ्चकार वर्तयाञ्चकर वर्तयाञ्चकृव वर्तयाञ्चकृम। ततः भुविलिटि वर्तयां बभूव वर्तयां बभूवतुः वर्तयां बभूवुः वर्तयां बभूविध वर्तयां बभूवथुः वर्तयां बभूव वर्तयां बभूव वर्तयां बभूविव वर्तयां बभूविम। ततः असिलिटि वर्तयामास वर्तयामासतुः वर्तयामासुः वर्तयामासिथ वर्तयामासथुः वर्तयामास वर्तयामास वर्तयामासिव वर्तयामासिम। ततः आत्मनेपदपक्षे वर्तयाञ्चक्रे वर्तयाञ्चक्राते वर्तयाञ्चक्रिरे वर्तयाञ्चकृषे वर्तयाञ्चक्राथे वर्तयाञ्चकृढ्वे वर्तयाञ्चक्रे वर्तयाञ्चकृवहे वर्तयाञ्चकृमहे। तदनन्तरं लुटिपरस्मैपदपक्षे वर्तयिता वर्तयितारौ वर्तयितारः वर्तयितासि वर्तयितास्थः वर्तयितास्थ वर्तयितास्मि वर्तयितास्वः वर्तयितास्मः। लुटिपरस्मैपदपक्षे वर्तयिता वर्तयिता नैव आत्मनेपदपक्षे वर्तयिता वर्तयितारौ वर्तयितारः वर्तयितासे वर्तयितासाथे वर्तयिताध्वे वर्तयिताहे वर्तयितास्वहे वर्तयितास्महे। लुटिपरस्मैपदपक्षे वर्तयिष्यति वर्तयिष्यतः वर्तयिष्यन्ति वर्तयिष्यसि वर्तयिष्यथः वर्तयिष्यथ वर्तयिष्यामि वर्तयिष्यावः वर्तयिष्यामः। आत्मनेपदपक्षे वर्तयिष्यते वर्तयिष्येते वर्तयिष्यन्ते वर्तयिष्यसे वर्तयिष्येथे वर्तयिष्यध्वे वर्तयिष्ये वर्तयिष्यावहे वर्तयिष्यामहे। लोटिपरस्मैपदपक्षे वर्तयतु वर्तयतात वर्तयतां वर्तयन्तु वर्तय वर्तयतात वर्तयतं वर्तयत वर्तयानि वर्तयाव वर्तयाम। आत्मनेपदपक्षे वर्तयतां वर्तयेतां वर्तयन्तां वर्तयस्व वर्तयेथां वर्तयध्वं वर्तयै वर्तयावहै वर्तयामहै। लङिपरस्मैपदपक्षे अवर्तयत् अवर्तयताम् अवर्तयन् अवर्तयः अवर्तयतम् अवर्तयत अवर्तयम् अवर्तयाव अवर्तयाम। आत्मनेपदपक्षे अवर्तयता अवर्तयेताम् अवर्तयन्त अवर्तयथाः अवर्तयेथाम् अवर्तयध्वम् अवर्तये अवर्तयावहि अवर्तयामहि। विधिलिङ्गिपरस्मैपदपक्षे वर्तयेत् वर्तयेतां वर्तयेयुः वर्तयेः वर्तयेतं वर्तयेत वर्तयेयं वर्तयेव वर्तयेम। आत्मनेपदपक्षे वर्तयेत वर्तयेयातां वर्तयेरन् वर्तयेथाः वर्तयेयाथां वर्तयेध्वं वर्तयेय वर्तयेवहि वर्तयेमहि। आशीर्लिङ्गिपरस्मैपदपक्षे वर्त्यात् वर्त्यास्तां वर्त्यासुः वर्त्याः वर्त्यास्तं वर्त्यास्त वर्त्यासं वर्त्यास्व वर्त्यास्म। आत्मनेपदपक्षे वर्तयीषीष्ट वर्तयीषीयास्तां वर्तयीषीरन् वर्तयीषीष्ठाः वर्तयीषीयास्थां वर्तयीषीढ्वं वर्तयीषीय वर्तयीषीवहि वर्तयीषीमहि। ततः तत्र लुङ्लकारः लुङि तत्र परस्मैपदपक्षे इडुविकल्पद्वारा उदितोवादि नाम इडुविकल्पद्वारा प्रकृते रूपव्यत्यासः भवति। तत्र परस्मैपदपक्षे लुङि अवीवृतत् अवीवृतताम् अवीवृतन् अवीवृतः अवीवृततम् अवीवृतत अवीवृतम् अवीवृताव अवीवृताम। नैव एकविधमेव रूपं भवति। अस्तु इति परस्मैपदपक्षे। आत्मनेपदपक्षे अवीवृतत अवीवृतेताम् अवीवृतन्त अवीवृतथाः अवीवृतेथाम् अवीवृतध्वम् अवीवृते अवीवृतावहि अवीवृतामहि। एवं खलु इत्यस्ति। लृङि परस्मैपदपक्षे अवर्तयिष्यत् अवर्तयिष्यताम् अवर्तयिष्यन् अवर्तयिष्यः अवर्तयिष्यतम् अवर्तयिष्यत अवर्तयिष्यम् अवर्तयिष्याव अवर्तयिष्याम। आत्मनेपदपक्षे अवर्तयिष्यत अवर्तयिष्येताम् अवर्तयिष्यन्त अवर्तयिष्यथाः अवर्तयिष्येथाम् अवर्तयिष्यध्वम् अवर्तयिष्ये अवर्तयिष्यावहि अवर्तयिष्यामहि।
उदितकरणविकल्प उदितकरणात् तु णिचः पाक्षिकत्वं भवति इत्युक्तं खलु। अतः तानि रूपाणि अधुना वदामः। लटि वर्तति वर्ततः वर्तन्ते वर्तसि वर्तथः वर्तथः वर्तामि वर्तावः वर्तामः। तत्र लिटि ववर्ता ववर्ततां ववर्तन् नैव ववर्ता ववर्ततुः ववर्तुः ववर्तिथः ववर्तथुः ववर्ता ववर्ता ववर्तिव ववर्तिम। लुटि वर्तिता वर्तितारो वर्तितारः वर्तितासि वर्तितास्थः वर्तितास्था वर्तितास्मि वर्तितास्वः वर्तितास्मः। लृटि वर्तिष्यति वर्तिष्यतः वर्तिष्यन्ति वर्तिष्यसि वर्तिष्यथः वर्तिष्यथ वर्तिष्यामि वर्तिष्यावः वर्तिष्यामः। लोटि वर्ततु वर्ततात् वर्ततां वर्तन्तु वर्ततात् वर्ततं वर्तत वर्तानि वर्ताव वर्तामः। लङि अवर्तत् अवर्तताम् अवर्तन् अवर्तः अवर्ततम् अवर्ततः अवर्तम् अवर्ताव अवर्ताम। विधिलिङि वर्तेत् वर्तेतां वर्तेयुः वर्तेः वर्तेतं वर्तेत वर्तेयं वर्तेव वर्तेम। आशीलिङि वृत्त्यात् वृत्त्यास्तां वृत्त्यासुः वृत्त्याः वृत्त्यास्तं वृत्त्यास्ता वृत्त्यासं वृत्त्यास्व वृत्त्यास्म। लुङि अवर्तीत् अवर्तिष्ठाम् अवर्तिषुः अवर्तीः अवर्तिष्ठम् अवर्तिष्ठा अवर्तिषम् अवर्तिष्व अवर्तिष्म। लृङि अवर्तिष्यत् अवर्तिष्यताम् अवर्तिष्यन् अवर्तिष्यः अवर्तिष्यतम् अवर्तिष्यत अवर्तिष्यम् अवर्तिष्याव अवर्तिष्याम। समीचीनं। ततः अग्रिमः धातुः भवति वृधु इति। भाषार्थकेषु अग्रिमः अयं धातुः। अस्यापि मूले वर्धयति वर्धति इति रूपद्वयं प्रदत्तं वर्तते। तत्र णिचि लघुपदे लघुपदगुणे च सति वर्धि इति धातुः भवति। अतः लटि परस्मैपदपक्षे वर्धयति वर्धयतः वर्धयन्ति वर्धयसि वर्धयथः वर्धयथ वर्धयामि वर्धयावः वर्धयामः। आत्मनेपदपक्षे वर्धयते वर्धयेते वर्धयन्ते वर्धयसे वर्धयेते वर्धयुत्वे वर्धये वर्धयावहे वर्धयामहे। ततः लिटि परस्मैपदपक्षे वर्धयाञ्चकार वर्धयाञ्चक्रतुः वर्धयाञ्चक्रुः वर्धयाञ्चकर्थ वर्धयाञ्चक्रतुः वर्धयाञ्चक्र वर्धयाञ्चकार वर्धयाञ्चकर वर्धयाञ्चक्रुव वर्धयाञ्चक्रुम। ततः भुविलिटि वर्धयां बभूव वर्धयां बभूवतुः वर्धयां बभूवुः वर्धयां बभूविथ वर्धयां बभूवथुः वर्धयां बभूव वर्धयां बभूव वर्धयां बभूविव वर्धयां बभूविम। असिलिटि वर्धयिता वर्धयितारो वर्धयितारः वर्धयितासे वर्धयितासाथे वर्धयिताध्वे वर्धयिताहे वर्धयितास्वहे। नैव असिलिटि तु वर्धयामास वर्धयामासतुः वर्धयामासुः वर्धयामासिथ वर्धयामासथुः वर्धयामास वर्धयामास वर्धयामासिव वर्धयामासिन। आत्मनेपदपक्षे वर्धयाञ्चक्रे वर्धयाञ्चक्राते वर्धयाञ्चक्रिरे वर्धयाञ्चकृषे वर्धयाञ्चक्राथे वर्धयाञ्चकृध्वे वर्धयाञ्चक्रे वर्धयाञ्चकृवहे वर्धयाञ्चकृमहे। अधुना लुटि परस्मैपदपक्षे वर्धयिता वर्धयितारो वर्धयितारः वर्धयितासि वर्धयितास्थः वर्धयितास्थ वर्धयितास्मि वर्धयितास्वः वर्धयितास्म। आत्मनेपदपक्षे वर्धयिता वर्धयितारो वर्धयितारः वर्धयितासे वर्धयितासाथे वर्धयिताध्वे वर्धयिताहे वर्धयितास्वहे वर्धयितास्महे। ततः अग्रे लृटि परस्मैपदपक्षे वर्धयिष्यति वर्धयिष्यतः वर्धयिष्यन्ति वर्धयिष्यसि वर्धयिष्यथः वर्धयिष्यथ वर्धयिष्यामि वर्धयिष्यावः वर्धयिष्यामः। आत्मनेपदपक्षे वर्धयिष्यते वर्धयिष्येते वर्धयिष्यन्ते वर्धयिष्यसे वर्धयिष्येथे वर्धयिष्यध्वे वर्धयिष्ये वर्धयिष्यावहे वर्धयिष्यामहे। लोटि परस्मैपदपक्षे वर्धयतु वर्धयतात् वर्धयतां वर्धयन्तु वर्धय वर्धयतात् वर्धयतं वर्धयत वर्धयानि वर्धयाव वर्धयाम। आत्मनेपदपक्षे वर्धयतां वर्धयेतां वर्धयन्तां वर्धयस्व वर्धयेथां वर्धयध्वं वर्धयै वर्धयावहै वर्धयामहै। लङि परस्मैपदपक्षे अवर्धयत् अवर्धयताम् अवर्धयन् अवर्धयः अवर्धयतम् अवर्धयत अवर्धयम् अवर्धयाव अवर्धयाम। आत्मनेपदपक्षे
अवर्धयता अवर्धयेताम् अवर्धयन्त अवर्धयथाः अवर्धयेथाम् अवर्धयध्वम् अवर्धये अवर्धयावहि अवर्धयामहि। ततः विधिलिङ्गिपरस्मैपदपक्षे वर्धयेत् वर्धयेतां वर्धयेयुः वर्धयेः वर्धयेतं वर्धयेत वर्धयेयं वर्धयेव वर्धयेम। आत्मनेपदपक्षे वर्धयेत वर्धयेयातां वर्धयेरन् वर्धयेथाः वर्धयेयाथां वर्धयेध्वं वर्धयेय वर्धयेवहि वर्धयेमहि। आशीर्लिङ्गिपरस्मैपदपक्षे वर्थ्यात् वर्थ्यास्तां वर्थ्यासुः वर्थ्याः वर्थ्यास्तं वर्थ्यास्ता वर्थ्यासं वर्थ्यास्व वर्थ्यास्म। आत्मनेपदपक्षे वर्धयीश्रेष्ठ वर्धयीश्रेयास्तां वर्धयीश्रेरन् वर्धयीश्रेष्ठाः वर्धयीश्रेयास्थां वर्धयीश्रेध्वं वर्धयीश्रेय वर्धयीश्रेवहि वर्धयीश्रेमहि। लुङिपरस्मैपदपक्षे अविवृधत् अविवृधताम् अविवृधन् अविवृधः अविवृधतम् अविवृधत अविवृधम् अविवृधाव अविवृधाम। आत्मनेपदपक्षे अविवृधत अविवृधेताम् अविवृधन्त अविवृधथाः अविवृधेथाम् अविवृधध्वम् अविवृधे अविवृधावहि अविवृधामहि। आशीर्लिङ्गिपरस्मैपदपक्षे अवर्धयिष्यत् अवर्धयिष्यताम् अवर्धयिष्यन् अवर्धयिष्यः अवर्धयिष्यतम् अवर्धयिष्यत अवर्धयिष्यम् अवर्धयिष्याव अवर्धयिष्याम। आत्मनेपदपक्षे अवर्धयिष्यत अवर्धयिष्येताम् अवर्धयिष्यन्त अवर्धयिष्यथाः अवर्धयिष्येथाम् अवर्धयिष्यध्वम् अवर्धयिष्ये अवर्धयिष्यावहि अवर्धयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः परस्मैपदपक्षे क्षन्तव्यः निजभावपक्षेपि यत्र रूपाणि भवन्ति तत्र लटि ववर्ध ववर्धतुः नैव वर्धति वर्धतः वर्धन्ति वर्धसि वर्धथः वर्धथ वर्धामि वर्धावः वर्धाम। लिटि ववर्ध ववर्धतुः ववर्धुः ववर्धिथ ववर्धतुः ववर्ध ववर्ध ववर्धिव ववर्धिम। लुटि वर्धिता वर्धितारौ वर्धितारः वर्धितासि वर्धितास्थः वर्धितास्थ वर्धितास्मि वर्धितास्वः वर्धितास्मः। लृटि वर्धिष्यति वर्धिष्यतः वर्धिष्यन्ति वर्धिष्यसि वर्धिष्यथः वर्धिष्यथ वर्धिष्यामि वर्धिष्यावः वर्धिष्यामः। लोटि वर्धतु वर्धतात् वर्धतां वर्धन्तु वर्ध वर्धतात् वर्धतं वर्धत वर्धानि वर्धाव वर्धाम। लुङि अवर्धत अवर्धयेताम् अवर्धन्त क्षन्तव्यः अवर्धत् अवर्धताम् अवर्धत अवर्धत् अवर्धः अवर्धतम् अवर्धत क्षन्तव्यः। पुनः वदामि प्रथमपुरुषम् अवर्धत् अवर्धताम् अवर्धन् अवर्धः अवर्धतम् अवर्धत अवर्धम् अवर्धाव अवर्धाम। विधिलिङ्गि वर्धेत् वर्धेतां वर्धेयुः वर्धेः वर्धेतं वर्धेत वर्धेयं वर्धेव वर्धेम। आशीर्लिङ्गि वृद्ध्यात् वृद्ध्यास्तां वृद्ध्यासुः वृद्ध्याः वृद्ध्यास्तं वृद्ध्यास्ता वृद्ध्यासं वृद्ध्यास्व वृद्ध्यास्म। लुङि अवर्धीत् अवर्धिष्टाम् अवर्धिषुः अवर्धीः अवर्धिष्टम् अवर्धिष्टा अवर्धिषम् अवर्धिष्व अवर्धिष्म। लृङि अवर्धिष्यत् अवर्धिष्यताम् अवर्धिष्यन् अवर्धिष्यः अवर्धिष्यतम् अवर्धिष्यत अवर्धिष्यम् अवर्धिष्याव अवर्धिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः भवति तत्र रुट कस्मिन् अर्थे इति चेत् पश्यामः। रुट लजि अजि दसि भृशि ऋषि शीक रुसि नट पुटि जी ची रधि रघि लघि रघि लघि वा रधि लधि वा पश्यामः। अहि रहि महि च अग्रे लडि तडि नल च अर्थात् च ग्रहणसामर्थ्यात् कोऽर्थः नाम भाषार्थः एव अस्ति। इतोपि भाषार्थकाः न समाप्ताः वर्तन्ते। भाषार्थकाः इतोपि एते अग्रे धातवः सन्ति इति भावः। नल इति धातुं यावत् इतोपि एते 20 धातवः भाषार्थकाः वर्तन्ते। समीचीनं। सर्वेषां भाषार्थकानां स्वार्थण्यन्तानां प्रकृते एव सङ्कलनं कृतमिति भाति। 31 पूर्वं पठिताः, अधुना 20 पुनः। अस्तु, रूपाणि वदामः। रुट इत्येतस्य णिचि परतः तत्र
लघुपदगुणे च सति रोटि इति धातुः भवति। अतः तत्र रूपाणि वदामः। तत्र लटिपरस्मैपदपक्षे रोटयति, रोटयतः, रोटयन्ति, रोटयसि, रोटयथः, रोटयथ, रोटयामि, रोटयावः, रोटयामः। आत्मनेपदपक्षे रोटयते, रोटयेते, रोटयन्ते, रोटयसे, रोटयेथे, रोटयध्वे, रोटये, रोटयावहे, रोटयामहे। लिटिपरस्मैपदपक्षे रोटयाञ्चकार, रोटयाञ्चक्रतुः, रोटयाञ्चक्रुः, रोटयाञ्चकर्थ, रोटयाञ्चक्रतुः, रोटयाञ्चक्र, रोटयाञ्चकार, रोटयाञ्चकर, रोटयाञ्चकृव, रोटयाञ्चकृम। ततः भुवि लिटि रोटयां बभूव, रोटयां बभूवतुः, रोटयां बभूवुः, रोटयां बभूविथ, रोटयां बभूवथुः, रोटयां बभूव, रोटयां बभूव, रोटयां बभूविव, रोटयां बभूविम। असि लिटि रोटयामास, रोटयामासतुः, रोटयामासुः, रोटयामासिथ, रोटयामासथुः, रोटयामास, रोटयामास, रोटयामासिव, रोटयामासिम। आत्मनेपदपक्षे रोटयाञ्चक्रे, रोटयाञ्चक्राते, रोटयाञ्चक्रिरे, रोटयाञ्चकृषे, रोटयाञ्चक्राथे, रोटयाञ्चकृड्भे, रोटयाञ्चक्रे, रोटयाञ्चकृवहे, रोटयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे रोटयिता, रोटयितारौ, रोटयितारः, रोटयितासि, रोटयितास्थः, रोटयितास्थ, रोटयितास्मि, रोटयितास्वः, रोटयितास्मः। आत्मनेपदपक्षे रोटयिता, रोटयितारौ, रोटयितारः, रोटयितासे, रोटयितासाथे, रोटयिताध्वे, रोटयिताहे, रोटयितास्वहे, रोटयितास्महे। लृटिपरस्मैपदपक्षे रोटयिष्यति, रोटयिष्यतः, रोटयिष्यन्ति, रोटयिष्यसि, रोटयिष्यथः, रोटयिष्यथ, रोटयिष्यामि, रोटयिष्यावः, रोटयिष्यामः। आत्मनेपदपक्षे रोटयिष्यते, रोटयिष्येते, रोटयिष्यन्ते, रोटयिष्यसे, रोटयिष्यथे, रोटयिष्यध्वे, रोटयिष्ये, रोटयिष्यावहे, रोटयिष्यामहे। लोटिपरस्मैपदपक्षे रोटयतु, रोटयतात्, रोटयतां, रोटयन्तु, रोटय, रोटयतात्, रोटयतं, रोटयत, रोटयानि, रोटयाव, रोटयाम। आत्मनेपदपक्षे रोटयतां, रोटयेतां, रोटयन्तां, रोटयस्व, रोटयेथां, रोटयध्वं, रोटयै, रोटयावहै, रोटयामहै। लङिपरस्मैपदपक्षे अरोटयत्, अरोटयताम्, अरोटयन्, अरोटयः, अरोटयतम्, अरोटयत, अरोटयम्, अरोटयाव, अरोटयाम। आत्मनेपदपक्षे अरोटयत, अरोटयेताम्, अरोटयन्त, अरोटयथाः, अरोटयेथाम्, अरोटयध्वम्, अरोटये, अरोटयावहि, अरोटयामहि। ततः विधिलिङिपरस्मैपदपक्षे रोटयेत्, रोटयेतां, रोटयेयुः, रोटयेः, रोटयेतं, रोटयेत, रोटयेयं, रोटयेव, रोटयेम। आत्मनेपदपक्षे रोटयेत, रोटयेयातां, रोटयेरन्, रोटयेथाः, रोटयेयाथां, रोटयेध्वं, रोटयेय, रोटयेवहि, रोटयेमहि। ततः आशीलिङिपरस्मैपदपक्षे रोट्यात्, रोट्यास्तां, रोट्यासुः, रोट्याः, रोट्यास्तं, रोट्यास्त, रोट्यासं, रोट्यास्व, रोट्यास्म। आत्मनेपदपक्षे रोटयिषीष्ट, रोटयिषीयास्तां, रोटयिषीरन्, रोटयिषीष्ठाः, रोटयिषीयास्थां, रोटयिषीध्वं, रोटयिषीय, रोटयिषीवहि, रोटयिषीमहि। लुङिपरस्मैपदपक्षे अरूरुटत्, अरूरुटताम्, अरूरुटन्, अरूरुटः, अरूरुटतम्, अरूरुटत, अरूरुटम्, अरूरुटाव, अरूरुटाम। आत्मनेपदपक्षे अरूरुटत, अरूरुटेताम्, अरूरुटन्त, अरूरुटथाः, अरूरुटेथाम्, अरूरुटध्वम्, अरूरुटे, अरूरुटावहि, अरूरुटामहि। ततः लृङि परस्मैपदपक्षे अरोटयिष्यत्, अरोटयिष्यताम्, अरोटयिष्यन्, अरोटयिष्यः, अरोटयिष्यतम्, अरोटयिष्यत, अरोटयिष्यम्, अरोटयिष्याव, अरोटयिष्याम। आत्मनेपदपक्षे अरोटयिष्यत, अरोटयिष्येताम्, अरोटयिष्यन्त, अरोटयिष्यथाः, अरोटयिष्येथाम्, अरोटयिष्यध्वम्, अरोटयिष्ये, अरोटयिष्यावहि, अरोटयिष्यामहि। इति इमानि रूपाणि रुट इति धातोः भाषार्थकस्य भवन्ति। अद्यतनपाठे तावत् एतावदेव भवतु। अग्रे अन्ये ये भाषार्थकाः लजि अजितसि पृषि इत्यादयः वर्तन्ते तान् धातून् वयम् अग्रिमे पाठे पठिष्यामः। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र तिङन्ते चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 31 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।